श्रीगुरुपादुकास्तोत्रम्। प्रणम्य संविन्मार्गस्थान् आगमज्ञान् महागुरून् प्रायश्चित्तं प्रवक्ष्यामि सर्वतन्त्राविरोधतः। प्रमाददोषजमल प्रविलापनकारणं प्रायश्चित्तं परं सत्यं श्रीगुरोः पादुकास्मृतिः। यस्य श्रीपादरजसा रञ्जते मस्तके शिवः रमते सह पार्वत्या तस्य श्रीपादुकास्मृतिः। यस्मै सर्वस्वमात्मानम् अप्येकवृत्तिभक्तितः समर्पयति सच्छिष्यः तस्य श्रीपादुकास्मृतिः। यस्य पादतले सिद्धाः पादाग्रे कुलपर्वताः गुल्फौ नक्षत्रवृन्दानि तस्य श्रीपादुकास्मृतिः। आधारे परमाशक्तिः नाभिचक्रे हृदाग्नयोः योगिनीनां चतुष्षष्ठिः तस्य श्री।